विश्वतोमुखो विश्वतो बाहुरुत विश्वतस्वात् संबाहुभ्यन्तमति सम्पदत्रेभ्यः भूमिजनदेव एकं नेत्रत्रयाय कुसर व्याचुरिराको मानस्तो केतने मानायकि मानो भूतमानो श्रीप्रीडिः मानो वीरन्द्रभाविनो पतिरे हतुबन्ध सदमित्वा हवामहे બેનો આચુરી રાખો ભાઈઓએ ત્રણ ચોપટી આવી રીતે વગાડવાની અને બે આંગળીથી ત્રણ તાળી પાડવાની ओम अस्त्राय फट બેનો આચુરી રાખો દૂધનો ગ્લાસ હાથમાં લઈને ભગવાન શિવ ઉપર થોડી થોડી ધારા કરવાની ओम नमः शिवाय ना जप करवा हरि ओम गणानां गणपति गोहवामहे प्रियानंद प्रियपति गोहवामहे जीवनवाणि गोहवामहे कुसुम आह्मयानि गिरवतमं जाति ब्रह्मा गायत्री त्रिशूल जगदेशु पञ्चासो प्रियकृष्ण कुसुजी विसंयन्द्वा द्विपदाश्चतुपदा त्रिपदा चन्द्रादि चन्द्राय सचन्द्राः सूचि संयन्द्वा सहस्रमाः सहचन्द्रस आवृतः सह प्रमाणितेन सप्तदेव्याः पूर्वे कामवन्दामणिर्वा अन्यारे भीरत्योरसिन्ना जिज्ञाकृतो दूरमुदिरेदनतदुदुदसतधैर्यैति दूरगमन ज्योतिकान् ज्योतिरेकान्तं मे मनः शिवसङ्कल्पवस्तु जेन कर्माण्य पशुमुनिगिनो जन्मे कृणवन्ति पितरे कुलीयाः सदपूर्वज्ञक्षमन्तः प्रजानन्दं मे मनः शिवसङ्कल्पवस्तु ॐ जन्मेगो जेन कर्माण्य पशुमुनिगिनो जन्मे कृणवन्ति पितरे कुलीयाः सदपूर्वज्ञक्षमन्तः प्रजानन्दं मे मनः शिवसङ्कल्पवस्तु जन्मपरिणामतजेतजयोगिरन्तर्गतं प्रयासो यस्मात् कर्मे किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पवस्तु जेन तद्भूतभुवनपरिजनपरिगृहीत्वपरितेन सर्वं मा जेन जन्मस्कार्यते सप्तभूता तन्मे मनः शिवसङ्कल्पवस्तु तस्मिन् रजः सामजति मुखे तस्मिन् प्रतिशिरारधना भाविवाराः तस्य उच्चितको सर्वभूतं प्रजानन्दं मे मनः शिवसङ्कल्पवस्तु हरि ओं सहस्रदीर्घः सहस्राक्षः सहस्रपाद सपूर्णिको सर्वतस्पर्वाद्यतिष्ठसान्वरम् पूर्वदेवे लघुसर्वज्ञ भूतञ्च भाव्यम् भूतामृतत्वशेषानुजतन्नेनादि भवति एतावारसमहिमात्मज्ञायां सपूर्वापादस्य विश्वभूतानि त्रिपादस्यां प्रददेवी त्रिपादुर्भवति पूर्वापादस्य पुनः तदोदिकं ज्ञानसाधनान् संयतितो विराजयाय विराजयति पूर्वः सजात्वत्यर्थतमस्यात् भूमिवतो पुरः तस्मात् यज्ञः सर्वभूतलेशः सामान्यतिरिचतकुसिजतिरे तस्मात् यज्ञस्मात् जायत तस्मात् स्वाजयन्त्यजेके जोगयतः गावो हरन्ते तस्मात् जाता अजावयः ओम तंजतंबरेक प्रोक्षण प्रोगंजनमतः देव देवाय जन्तसाध्यायिकैश्चित्तपूर्वकं यद्दुःखद्राप्यतपयन्त उकंकिमस्याशित्यं बाहुकिं गुरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः गुरुतस्य जद्वैस्याप्तिराकुशूद्रो अजायत चन्द्रमामनसो जातशुक्तो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्याः आसितन्तरिक्षमो शीर्ष्णोर्ये ऊसमर्तः पृथिव्यां भूगर्जिता श्रोत्रात्तः लोकामकल्पयन्नादिपूर्वकेण हविषा देवाजितमदन्पतः वसन्तोऽस्यासीता जङ्गलीकुमैर्मः शरद्भिः सप्तास्यासन्परिते श्री सप्तसमिताः कृताः देवजितगन्धर्वाणां दुर्गकुसुमजन्नीरजितमे जन्तदेवास्थानि धर्माणि प्रधान्यासन्ना देहनाकं महिमानं सजन्तर्गुभ्ये साध्याः सत्यदेवाः ओम अद्भ्याः समृता पृथिव्यैरसाज्ञस्वकर्मणः समवर्तिता के तस्य त्वष्टा विदधति रूपमेति तन्वत्कस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वादि पृथिवेति नान्यः बन्धः विद्यते येनाय प्रजापतिश्चरति गर्भेऽन्तर्जायमानो भवता विजायते तस्य योनि परिपश्यन्ति जीरासस्मिन् हतस्तुर्भुवनानि विश्वात् जो देवेभ्यः प्रतिजो देवानां पुरोहितः पुष्पो जो देवेभ्यो जातो नमोरुचाय ब्राह्मणे रुचं ब्राह्मणजनेन्द्रो देवा अग्रेतत् ब्रुवन् जस्त्वैवं ब्राह्मणो विद्यातस्य देवा असर्वस्य श्रेष्ठते लक्ष्मीश्च पत्न्या बहुरात्रि पार्श्वे नक्षत्राणि रूपमशिरो ध्यात्तमाश्रण्यथानकं मैखान सर्वलोकं मैखान ओम आसोसितानुग्रहपूर्ण भीमो गणागणाक्षो गणशयगणिनामसंग्रन्थमिनिमिख एकविलासप्रभुसेनाय सकमिन्द्रः संग्रन्थनेनामिगणजिस्नादुकारेण दुश्चपनेन दिष्णातुदित्रेण ध्वयत्तदसात्मजिदोनरैकोस्तेन विष्णा सरिकोस्ते सनिकं विपिर्वसितकुसृणसहितैन्द्रोगणेन सकुसृष्टति सोमपापाहो सर्द्युग्रधर्मा प्रतिहिता विरस्ता बृहस्पति पदे दियार्तेन रक्षः मित्रम् उपपादमानः प्रपञ्चसेनाः प्रवीणो जिताजैन स्वाकमत्येतारथानम् बलविद्यास्तवीराः सवीराः प्रस्थानवाणि सोमानुग्रह विवीर सहोजाति देव्यो नमोऽस्तु देवो बन्धु दैनो वर्धयन्तु तेजन्विको जिष्णो त्रिस्थितमे खाञ्जं वेदद्वः ओम गुरुभुवस्वधाम सदाशिव मृत्युंजय महारुद्राय नमो नमः अमृताभिषेकोऽस्तु ते अमृताभिषेकः पाणिनो परस्पत भगवान पर चढ़ावी दियो બે હાથ જોડી ભગવાનને નમસ્કાર કરો हरि ओम तच्चक्षुर्देवाहितं पुरस्ताच्चुक्रमुच्चारता वस्यैम शरदः सतञ्जीवेम शरदः सदग्गो श्रेणुयाम शरदः सतं प्रभ्रवाम शरदः सतमदीनाः स्याम शरदः सतं भूयश्च शरदः सतात सुमित्रियान पापघोखदयः सन्तु
सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्वान् दृष्टिजन्यभयं विग्मः ॐ सर्वे खाभ एकप्रेदाना घोरसो जस्सामे सर्वे खामे वैनामे तद्वेदाना घोरसेनाभिगिञ्जति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु शुद्धोदकस्नानम् ओम युवासुवासाः प्रवीत आकाशौ श्रेयान् भवति जायमानः अन्धिरासः कवय उन्नयन्ति स्वाध्यो मनसा देवयन्तः सांसदा शिवाय मृत्युञ्जयाय महारुद्राय नमो नमः वस्त्रोपवस्त्रं समर्पयामि यज्ञोपवीतं तमे जनैले वसो जनई नावे तो सुधर्म दड़ो सेमाथी एक टुकड़ो दड़ी भगवाने यज्ञोपवीत अर्पण करो यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत् सहजं पुरस्तात् आयुष्यमग्नं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं परमस्तुतेयः ओम भर्गोस्वा सांसदास्य मृत्युञ्जय महारुद्राय नमो नमः यज्ञोपवीतं समर्पयामि यज्ञस्य त्वा यज्ञोपवीतेन उपनह्यामि भगवान पर यज्ञोपवीत चढ़ावी दो ए थઈએ પછી પાણીને આચમણી ભરી અને બે વખત ભગવાનની બાજુમાં પાણીની ચમચી મૂકી દેવી ઓમ વસ્ત્રાંતે યજ્ઞોપવીતાંતે આચમણીએ દ્વયં સમર્પયામિ अथवा तिलकीकरणम भगवान चंदन तिलक करो एनी पर चोखा लगाड़ो ओम त्वां गंधर्वाकनो स्वामिन्द्रस्वां बृहस्पति वामो गदे सोमो राजा विद्वान् निक्षमाद विच्यत सांसदास्य मृत्युंजय नमो नमः चंदनं समर्पयामि अक्षतानि समर्पयामि पुष्पमालिकां भगवान ने पुष्प अर्पण करो पुष्पनी माला लेवा ए अर्पण करो ने जे जटा ले आवे पर भगवान पास लगाड़ी दो ओम माल्यादीनि सुगंधीनि मालत्यादीनि मयि प्रभो मयानीतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् ओम भूर्भुवस्वः सांसदास्य मृत्युंजय महारुद्राय नमो नमः पुष्पमालिकां विभूषयामि ओम करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परादम् बता भगवान ने विधिपत्र अर्पण करजो ओम त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्म पाप संहारं एकबिल्वं शिवार्पणं सांसदास्य मृत्युंजयाय नमो नमः बिल्वपत्राणि विभूषयामि जय शिव ओंकारा प्रभु हर शिव ओंकारा ब्रह्मा विष्णु सदा शिव अर्धांगीधारा ओम हर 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 महादेव एकानन चतुरानन पंचानन राजे शिव पंचानन राजे हंसासन गरुडासन हंसासन गरुडासन वृषवाहन साजे ओम हर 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 महादेव दो भुज चार चतुर भुज दस भुज अति सोहे शिव दस भुज अति सोहे तीनों रूप निरखता त्रिभुवन जन मोहे ओम हर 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 महादेव श्वेतांबर पीतांबर वाघांबर अंगे शिव वाघांबर अंगे सनकादिक प्रभुतादिक भूतादिक संगे ओम हर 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 महादेव ब्रह्मा विष्णु सदा शिव जानत अविवेका शिव जानत अविवेका प्रणवाक्षर के मध्य ये तीनों एका ओम हर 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 महादेव त्रिगुण स्वामी जी की आरती जे कोई नर गावे प्रभु जे भावे गासे भणे शिवानंद स्वामी सुख संपत्ति दासे हर कैलासे दासे ओम हर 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 महादेव ओम हर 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 महादेव कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसंतम
वरदयारविन्दे भवं भवानी सहितं नमामि मङ्गलं भगवान् शम्भुध्वज मङ्गलं पार्वतीनाथो मङ्गलायस्तनोहरः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते नारायणी नमोस्तुते। आरती ની થાળી નીચે મૂકી દેવી જમણા હાથમાં પાણી લઈ 3 વખત પ્રદક્ષિણા કરી આપવી। ઓમ યાની કાની ચ પાપાની જન્માંતરકૃતાનિ તાनि સર્વાણि નશ્યન્તો પ્રદક્ષિણાં પદે પદે પ્રદક્ષિણાં પદે પદે પુષ્પાભ્યાं દેવતા અભિવંદનમ્ અભિવંદનમ્ અભિવંદનમ્। ડાબા હાથથી આરતી વાળી જમણા હાથથી ભગવાનને આરતી આપી દેવી। હસ્તાભ્યાં દેવતા અભિવંદનમ્ હસ્તાભ્યાં દેવતા અભિવંદનમ્ હસ્તાભ્યાં દેવતા અભિવંદનમ્। भगवान ने आरती आप्या बाद आरती ने थाली नीचे मूकी बे हाथ तबाके तुम्हारे जात आरती ले लेवी स्वात्म कल्याणार्थे आत्मा अभिवंदनम् हृदय गौरी कोमल विशालं च देवता नमस्कारः मंत्र पुष्पांजलि क्षमा याचनाम्। डाबो हाथ मोढा पासे राखवो जमणा हाथથી ભગવાનને 5 વખત ભોગ લગાડવા। ओम प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। एक वक्त पानी ની ચમચી ભગવાનની બાજુમાં મૂકી દેવી। મધ્ય હસ્ત પ્રક્ષાલનમ સમર્પયામિ મુખ પ્રક્ષાલનમ સમર્પયામિ કરોદમર્દનાર્થે જલમ સમર્પયામિ તથા ચ નમસ્કારં નમસ્કરોમિ ચ। હાથની અંદર ફૂલ રાખવા ભગવાન પાસે ક્ષમા યાચના મંત્ર પુષ્પાંજલિ જે પણ અલગ અલગ પ્રકારના ગુલાબ ને બીજા ફૂલ લઈ આવ્યો બધા હાથની અંદર રાખજો। ભગવાન પાસે ક્ષમા યાચના કરવી કે યથાશક્તિ રુદ્રાભિષેક કર્યો અંદર કોઈ પણ પ્રકારની ક્ષતિ ભૂલચૂક રહેતી હોય તો કૃપા કરી તમારા બાળક સમજી એમને ક્ષમા કરજો અને આવા ને આવા આશીર્વાદ અવસર રૂડા પ્રદાન કરતા રહેજો અને જે પણ કર્મ કર્યું છે તેનો શુભ ફળ આપનારા દેવતા કરજો। મનની અંદર ભગવાન શિવજી માં પાર્વતીનું સ્મરણ કરવું। આવાહનમ ન જાનામિ કવાર્ચનમ પૂજામ ચૈવ ન જાનામિ ક્ષમસ્વ પરમેશ્વર ગતમ પાપમ ગતમ દુઃખમ ગતમ દારિદ્ર્યમેવ आगत सुख संपत्तिर पुण्योहम नव दर्शना क्षमा याचना मंत्र पुष्पांजलि समर्पयामि। भगवान अर्पण करो बोलिए श्री हरि हर महादेव की जय। ओम नमः पार्वती पतये हर